ज्ञानामृतरसो येन सकृदा स्वादितो भवेत्। ससर्वकार्यमुत्सृज्य तत्रैव परिधावति। अयि ज्ञानामृतरसाप्लाविताः कार्यनिष्णाताः संस्कृतभाषाप्रियाः वीक्षकाः, वार्तावली कार्यक्रमस्य प्रसार्यमाणे नूतने एतस्मिन् अंके एषः अहं गवीश द्विवेदी अभिवादये सर्वान्। सर्वकार्यमुत्सृज्य संस्कृतकार्यार्थं सदा समुत्सुकाः दर्शकाः। अहमेष नारायणदत्तमिश्रः अपि सविनयं भवतां भवतीनां च करोमि स्वागतं स नमः। दर्शकाः, लोके प्रत्येकमपि कार्यस्य तद्गतचेष्टायाः वा भवति कश्चन प्रभावः। स च प्रभावः यथा यथं विभिन्नेषु मनुजेषु जायते। परं जगति केचन तथाविधाः अपि सन्ति येषु कार्याकार्ययोः प्रभावः नैव भवति। तादृशाः कथम् अभिज्ञायन्ते इत्येव बोधयति एतदङ्कीयं सुभाषितम् अपि। सुभाषितेन गीतेन युवतीनां च लीलया मनो न भेद्यते यस्य स योगी यथवा पशुः। जिस मनुष्य का मन अच्छे भाषण से, मधुर गीत से अथवा युवतियों की लीला से नहीं खिलता, वह निश्चित रूप से एक योगी है अथवा एक पशु। A person whose mind does not blossom by an eloquent speech, a melodious song, and the elegance of young women is surely a yogi or an animal. सुष्ठु प्रासंगिकं च एतत् सुभाषितं। सुभाषितात् परं सम्प्रतिक्रमः अस्ति वार्तावल्यां विविधघटना संज्ञानस्य। एतदर्थं च वार्तावल्याः प्रत्येकस्मिन् अंके प्रस्तुमः वयं प्रवाहि वार्ताक्रमम्, यत्र देश विदेशगताः समाज राजनीति खेलादि विभिन्न क्षेत्रगताः सप्ताहावधिकाः चिताः वार्ताः प्रवाहमयस्वरेण उपस्थाप्यन्ते। कनाडा देशस्य प्रधानमन्त्रिणे नरेन्द्र मोदिने प्रदत्तवान् सप्तदेशानां समूहवर्ति शिखरसम्मेलनस्य आमन्त्रणं। प्रधानमन्त्रिणं मार्क कार्नी इत्येतं नैर्वाचनिकविजयार्थं शुभकामनाः विनिवेद्य शिखरसम्मेलनस्य आमन्त्रणार्थं धन्यवादं प्रकटितवान् प्रधानमन्त्री मोदी। प्रधानमन्त्री नरेन्द्र मोदी जम्मूकश्मीरे विश्वस्य सर्वतः उन्नतं रेलमार्गगतं चिनाब सेतुं समुद्घाटितवान्। अनेन सहैव देशस्य प्रथमं तन्त्रीसमाश्रितं रेलगतसेतुम् अथ श्रीमाता वैष्णोदेवी कटरा इत्यतः श्रीनगरपर्यन्तं सञ्चाल्यमानं वन्दे भारत इत्याख्यं द्रुतगामी रेलयानम् अपि असौ समारब्धवान्। राष्ट्रीय जनतांत्रिक संयुतेः प्रवर्तमाने प्रशासने 11 वर्षाणां सुशासनक्रमे प्रधानमन्त्री जनसञ्चारमाध्यमेषु स्वविचारान् उपस्थापितवान्। असौ उक्तवान्, सेवार्थम् अथ निर्धनकल्याणार्थं समर्पितः आसीत् प्रशासनस्य प्रत्येकमपि पदक्रमः। 11 वर्षपूर्तौ विभिन्नक्षेत्रेषु प्रसिद्धाः जनाः प्रधानमन्त्रिणः कार्यं भृशं प्रशस्तवन्तः। भारत ऑस्ट्रेलिया देशयोः राजनयगत सम्बद्धानां पञ्चवर्षपूर्त्यवसरे राजधान्यां नवदिल्ल्याम् उभयोः देशयोः रक्षामन्त्रिणोः महत्वपूर्णम् उपवेशनं सञ्जातम्। सिक्किम प्रशासनं राष्ट्रियावत् प्रतीकारबलम् अथ सैन्यबलं च संयुज्य व्यापकसाहाय्याभियानं प्राचालयन्। सिक्किम राज्यस्य पूर्वतने भागे अतिवृष्ट्या भूस्खलनेन च तत्र निबद्धाः पर्यटकाः प्रशासनेन सुरक्षितरीत्या बहिः आनीताः। पाकिस्ताने वित्तीय स्थिति परिष्करणम् अभिलक्ष्य एशियन डेवलपमेंट बैंक इत्येतेन प्रथितेन कोषेण प्रदीयमानस्य $80 कोटि सम्मितस्य अनुदानानुमोदनस्य विषये भारतपक्षतः दृढा आपत्तिः ख्यापिता। प्रथितेन कोषेण यथायथं निरीक्षणपरं विशेषावधानं प्रदीयेत इति भारतेन प्रकटिता आशा। रिजर्व बैंक ऑफ इंडिया इत्येतस्य नूतनमौद्रिकनीतेः उद्घोषणायाः अनुसारं निक्षेपमित्यां 50 अंकानां न्यूनता अभवत्। फलतः निक्षेपमितिः प्रतिशतं 5.5 संवृत्ता। डोनाल्ड ट्रम्प इत्यसौ पुतिन इत्यनेन सह दूरभाषिकं विस्तृतवार्ताम् अकरोत्। रशिया देशस्य योद्धृविमानेषु जातस्य आक्रमणस्य कृता चर्चा। पुतिन इत्यसौ प्रत्याक्रमणस्य कृतवान् वार्तां। रशिया यूक्रेनयोः मिथः सम्प्रति शान्तेः भावना नास्ति।
खेलजगति प्रसिद्धायाम् IPL इत्याख्यायां क्रिकेट् प्रतियोगितायां 17 वर्षाणाम् अनन्तरं रॉयल चैलेंजर्स् बेंगलुरु इत्येतत् दलं विजयश्रियं समर्जितवत्। RCB दलेन पंजाब किंग्स् इत्येतत् दलं 6 धावनाङ्कैः पराजितम्। विजयमालक्ष्य तावत् अत्युत्साहे बेंगलुरु क्रिकेट् क्रीडाङ्गणात् बहिः जनसम्मर्दस्य अनियन्त्रणे 11 दर्शकानाम् अभवत् मृत्युः। IPL इत्यस्य अध्यक्षः अरुण धूमलः प्रकटितवान् दुर्घटनायां महत् दुःखम्। अन्ताराष्ट्रिय योग दिवसः अस्ति आसन्न। प्रायः देशस्य विभिन्नेषु संस्थानेषु योग शिबिराणाम् आयोजनम् अस्ति क्रियमाणम्। योग साधकाः जनसामान्यान् योग महात्म्यं ख्यापयन्तः सन्ति। देश विदेश घटनाक्रमेण ज्ञाताः विविधाः विषयाः। एतस्मिन्नेव क्रमे ज्ञातव्यमस्ति यत् अन्ताराष्ट्रियः योग दिवसः आसन्नप्रायः एव। विभिन्नेषु संस्थानेषु एतस्मिन् प्रसङ्गे सज्जताः क्रियमाणाः सन्ति। अनेकाः संस्थाः अनेकानि सङ्घटनानि वा अत्र सोत्साहं भागं गृह्णन्ति। केन्द्रजप्रभागे तावत् एतस्मिन् अङ्के योगाधृतमेव अस्ति वृत्तमपि। किमस्ति अत्र विवृतम् आयान्तु जानीमः। ऋषीणां मुनीनां योगिनां च तपस्थली अस्ति भारतम्। भारते च योगस्य ऐतिह्यम् अत्यन्तं प्राचीनम् अस्ति। योगः केवलं शारीरिकव्यायामः एव न, अपि तु आत्मनः उन्नयनस्य, मानसिकसन्तुलनस्य, जीवनस्य समग्रविकासस्य च साधनभूतः अस्ति। योगः तु परम्परया प्रत्येकस्मिन् भारतीये अन्तर्भूतः भवति। भारतस्य गुरुकुलशिक्षाप्रणाल्याः च प्रमुखः केन्द्रभूतः आसीत् योगः। आधुनिके युगे अपि भारते विविधयोगसंस्थानानि योगस्य प्राचीनां परम्परां संरक्षितुम् अहर्निशं कार्यरतानि सन्ति। एतादृशेषु संस्थानेषु अग्रभूतानि सन्ति कतिपयानि प्रमुखयोगसंस्थानानि। द योग इन्स्टिट्यूट् विश्वस्मिन् योगस्य सर्वथा प्राचीनयोगसंस्थानत्वेन ख्यातम् अस्ति। 1890 वर्षे डॉक्टर योगेन्द्रवर्येण स्थापितम् एतत् संस्थानं मुम्बैमहानगरस्थितमस्ति। योगसाधकेभ्यः विविधाः उपक्रमाः अत्र आयोज्यन्ते। एतस्मिन्नेव क्रमे प्रतिष्ठितमस्ति बिहारराज्यस्य मुङ्गेरस्थितं बिहार स्कूल ऑफ योग इत्येतत् संस्थानम्। स्वामी सत्यानंद सरस्वती द्वारा स्थापितम् एतत् संस्थानं योगस्य पारम्परिकस्वरूपे अथ कर्मयोग सेवाध्यान साधनादिषु केन्द्रितमस्ति। दिल्लीस्थितं भारतप्रशासनस्य आयुष मन्त्रालयस्य अन्तर्गतं प्रवर्तमानं मोरार्जी देसाई राष्ट्रिय योग संस्थानमपि एतस्मिन् क्रमे अग्रत्वं भजते। योगसम्बद्धायाः औपचारिकशिक्षायाः कृते एतत् संस्थानम् अधिविश्वं प्रकीर्तितम् अस्ति। तथैव राराज्यते योगदा सत्संग सोसाइटी ऑफ इंडिया इत्येतत् संस्थानम्। परमहंस योगानन्दवर्येण संस्थापितम् एतत् संस्थानं विशेषरूपेण क्रियायोगार्थं विश्वप्रसिद्धमस्ति। आत्मसाक्षात्कारक्रमे एतस्य संस्थानविशेषस्य पाठमाला अत्यन्तं प्रभाविनी सिद्ध्यति इति साधकानां भवति अभिप्रायः। तथैव अय्यङ्गारयोगपरम्परायाः, शिवानन्दयोगपरम्परायाः, अन्यपरम्पराणां च विभिन्नानि संस्थानानि उत्तराखण्डे दक्षिणवर्तिराज्येषु च सन्ति। प्रत्येकमपि संस्थानस्य काचित् विशिष्टा परम्परा च भवति। भारते योगसंस्थानानां वैविध्यं प्राचुर्यं च एतत् प्रदर्शयति यत् योगाभ्यासार्थम् अथ योगसम्बद्धं सर्वविधं ज्ञातुं पर्याप्तसंस्थानानि सन्ति। वैदेशिकाः अपि अतिमात्रम् एतेषु संस्थानेषु आसनादिभिः सह योगदर्शनं तत्सम्बद्धं साहित्यं च पठन्ति। यतः योगः केवलम् आसनप्राणायामधारणाध्यानपर्यन्तं सीमितः न भवति, अपि तु स्वस्थजीवनपद्धतेः साधनभूतः भवति। योगसंस्थानानि एतानि अभ्यासकर्तारं साधकं सर्वदृशा परिष्कृत्य आध्यात्मिकोन्नयनार्थं प्रेरयन्ति। अथ च भारतस्य प्रत्येकमपि जनाय मार्गदर्शकत्वेन सिद्ध्यन्ति। वयमपि योगसंस्थानगतपरम्पराम् इमाम् अनुसरन्तः स्वजीवनं सन्तुलितं, शान्तिपूर्णं, समृद्धं च कुर्याम। अथ ऋषीणां योगिनां वा तपः प्रसादत्वेन जीवने सन्धार्य योगदीप्ताः भवेम। गवीषद्विवेदि विहितं वार्तावलिवृत्तं डीडी न्यूज़।
शोभनं वृत्तम् अस्माभिः सर्वैः अपि योगः आश्रयणीयः कलिकाले तस्मिन् योगः सदा पथ्यः आम् योगसम्बद्धायाः प्रस्तुतेः अनन्तरं सम्प्रति प्रविशामः वार्तावल्याः अग्रिमं तृतीयाख्यं प्रभागं प्रति। भवन्तः जानन्ति एव यदेतस्मिन् प्रभागे वयं केनचित् संस्कृतसंस्कृतिविदा सह साधितं संवादं प्रदर्शयामः। एतस्मिन् च क्रमे युवसंस्कृतविदुषा सह दृश्याङ्कितः संस्कृतप्रचारप्रसारविषयकः संवादः अस्ति प्रदर्शनार्थम् अत्र सिद्धः। प्रियदर्शकाः नमस्काराः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः युवा विद्वान् यः व्याकरणे अपि तथैव प्रवीणः साहित्ये अपि वस्तुतः असौ विद्वद्वरेण्यत्वं भजते। साम्प्रतं वयं वार्तां कुर्मः तावत् डॉक्टर प्रियव्रत मिश्रेण सह। नमो नमः, स्वागतं च। नमो नमः। नमो नमः। मम प्रथमः प्रश्नः भवदीयः प्रकल्पविशेषः नाम मन्ये वैयाकरणानां प्रकल्पविशेषः साधुशब्दविशेषं प्रयुञ्ज्महे इति तत्र कश्चन तत्र प्रकल्पः भवत्कः किमत्र वैशिष्ट्यं? साधुशब्दं प्रयुञ्ज्महे इति कश्चन ग्रन्थः तत्र अस्माकं भाषायां भाषाप्रवाहे अनवधानजन्यदोषाः क्वचित् प्रान्तीयभाषाकारणतः वासनया च दोषाः सम्भवन्ति। यथा महानता इति शब्दः बहुधा प्रयुज्यते। वस्तुतः महानता इति संस्कृते स शब्दः असाधुरेव, यतोहि मूलं तु महत् इति शब्दः, तत्र भावार्थः तल्प्रत्यये कृते महत्ता इति स्यात्, महानता इति न स्यात्। एवम् एतादृश भूरिशः प्रयोगाः तत्र प्रान्तीयभाषावासनया भवतु, कदाचित् अनवधानजन्यदोषाः अपि भवन्ति। अतः मम अध्ययनकालतः एव यदा यदा यतोहि अहं दक्षिणदेशे अधीतवान्, अतः सर्वदा तत्र संस्कृतेनैव व्यवहारः भवति स्म, परन्तु तत्रापि कन्नड भाषायाः दुष्टाः प्रयोगाः दृश्यन्ते स्म, कदाचित् आन्ध्रभाषाप्रभावात् दोषाः जायन्ते स्म। अतः एतत् सर्वं मम मनसि तदानीमेव आसीत् छात्रदशायाम्। अतः तत् मनसि कदाचित् आसीत्। इदानीम् एतादृशः सन्दर्भः इतः पूर्वमपि दुर्घटवृत्तिः, शरणदेवस्य दुर्घटवृत्तिः अस्ति। तत्रापि असाधुप्रयोगाणां कथं पाणिनीयत्वं प्रतिपादयितुं शक्यते इति तद्दिशि तैः यत्नः कृताः। तथैव चारुदेवशास्त्रिणां शब्दापशब्दविवेकः, वाग्व्यवहार आदर्शः, एषु दिनेषु जनार्दन हेगडेवर्याणां भाषापाकः, शुद्धिकौमुदी इत्यादयः ग्रन्थाः सन्ति एव, परन्तु इतोपि तादृशाः ग्रन्थाः अपेक्षन्ते, यतोहि अस्माकं व्यवहारे अनवधानवशात् बहवः दोषाः जायन्ते। अतः केचन शब्दाः मम दृष्टौ ये शब्दाः आगताः तादृशानां शब्दानां सङ्कलनं कृत्वा तत्र पाणिनीयत्वं कथं स्यात् इति ससूत्रं सोदाहरणं काव्येषु कथम् उदाहरणम् अस्ति इति कश्चन प्रयत्नः मया व्यधायि ग्रन्थरूपताम् इदानीं स प्रयत्नः जातः। बहु सम्यक्। वस्तुतः साम्प्रतिके नाम संस्कृतभाषायां सरलकठिनयुग्मं भवति, अथ तत्र लोकप्रयोगशास्त्रप्रयोगयुग्मं भवति। तत्र उभयत्र वैशिष्ट्यमस्ति, तथापि क्वचित् एवं प्रसक्तिः भवति यत् सरलसंस्कृतमेव प्रयुक्तव्यं, क्वचित् न एतत् क्लिष्टसंस्कृतमस्ति, अथवा एतत् शास्त्रप्रयोगः अस्ति, नाम एषः तत्र व्यवहारप्रयोगः अस्ति। तर्हि नाम युग्मानाम् ईदृशानां कथमिव अन्वितिः स्यात् येन संस्कृतस्वरूपं संरक्षितं स्यात्, अतः नाम येपि पृथक् पृथक् युग्मे नाम सन्ति तेपि नाम सन्तुष्टाः स्युः। वस्तुतः भाषा कापि कठिना न भवति। भाषा व्यवहारेणैव भाषा, यतोहि अस्माकं मातृभाषा अपि यदा बाल्यदशायाम् अस्माभिः सा भाषा अभ्यस्ता, आद्यदशायां सा भाषा सरला इति वक्तुं न शक्यते। इदानीं यतोहि बहु अभ्यस्ताः वयम्, अतः सा भाषा सरला इति भाति। तथैव संस्कृतस्य स्थितिः अपि तथैव। आद्यदशायां यदा वयं संस्कृतस्य अभ्यासं कुर्मः तदानीं तु सरला भाषा भवेदेव, यतोहि यथा अस्माकं प्रान्तीयभाषा मातृभाषा भवति तथा संस्कृतभाषा भवति इति वक्तुं न शक्यते। क्वचित् परिवर्तनानि दृश्यन्ते एव, यतोहि प्रकृतिप्रत्यात्मिका इयं भाषा, अतः क्वचित् परिवर्तनं तु दृश्यते एव। तथापि
आद्यदशायां व्यवहारकाले यद्यपि भाषा सरला स्यात् तथापि क्रमेण यदा वयम् अग्रे सरामः तत्र किञ्चित् यदि प्रयोगपुरस्सरम् अस्माकं भाषा यदि स्यात् तदा काव्यानां पठने अध्ययने अध्यापने नाटकानाम् अध्ययने अध्यापने अस्माकं बोधोऽपि स्यात् बोधयितुमपि शक्नुमः वयं न केवलं सरला भाषा यदि केवलं तस्याः एव अभ्यासश्चेत् कदाचित् काव्य अध्ययने नाटकादीनाम् अध्ययने कदाचित् काठिन्यम् अनुभूयेत तस्मात् भाषा यद्यपि आद्यदशायां सरला स्यात् तत्र अस्माकं विप्रतिपत्तिः नास्ति तथापि कालक्रमेण तु यतोहि इदानीं 2000 धातवः सन्ति बहुविधाः प्रत्ययाः तत्र उपदिष्टाः सन्ति तर्हि तेषां प्रत्ययानां तेषां धातूनां का गतिः स्यात् यदि तेषां प्रयोगः न स्यात् तस्मात् आद्यदशायां भवतु नाम सरला भाषा परन्तु कालक्रमेण वयं पुनः यत् गभीरं तत्त्वं भाषायाः अस्याः वर्तते तद्दिशि अस्माकं प्रयत्नः नूनमेव स्यात् तदानीमेव अस्याः भाषायाः प्रकृतं वैशिष्ट्यं वयं ज्ञातुं शक्नुमः केवलं गच्छामि पठामि इति कथनेन तावता इयं भाषा नायाति इतोपि वैशिष्ट्यं किमस्ति इति तद्दिशि अस्माकं यत्नः भवेत् अतः उभयथापि अस्माकं प्रयोगः स्यात् सत्यं सोपानारोहणं स्यात् सक्रमं तर्हि अग्रिमः प्रश्नः मम एतेन एव सम्बद्धः यत् तत्र प्रधानमन्त्री नरेन्द्रमोदी अपि विकसितभारतार्थं भाषाणां तत्र गौरवं तत्र अवगच्छति विशेषतः संस्कृतं प्रति अपि तदीया मतिः सम्यक् अस्ति तर्हि अहं ज्ञातुकामः विकसितभारतार्थं प्रधानमन्त्रिणः तत्र मन्तव्यविशेषः यः अस्ति सः कथमिव प्रतिफलितः स्यात् संस्कृतभाषया एवं तत्र विकसित भारत एट 2047 इति कश्चन प्रकल्पः अस्माकं प्रधानमन्त्रिणां वर्तते यदा अस्माकं देशः शततमजयन्तीं परिपालयिष्यति स्वातन्त्र्योत्सवस्य तदानीम् अस्माकं देशः कथं स्यात् आर्थिकदृष्ट्या शैक्षिकदृष्ट्या सांस्कृतिकदृष्ट्या सर्वतोभावेन अस्माकं देशः कथं स्यात् तदर्थम् इदानीम् आरभ्यैव अस्माकं प्रयत्नः स्यात् इति खलु स प्रकल्पः प्रधानमन्त्रिणा तत्र अस्माकं संस्कृतज्ञानां का भूमिका स्यात् यतोहि इयं भाषा न केवलम् अस्माकं शास्त्राणि बोधयति न केवलम् अस्माकं संस्कृतिं बोधयति परन्तु अनया भाषया विज्ञानमपि उपनिबद्धं वर्तते इति बहुधा अस्माभिः सभासु श्रूयते उच्यते च परन्तु केवलं कथनेन न सिद्ध्यति तस्मात् अस्याः अनया भाषया यद् वैज्ञानिकं तत्त्वम् उपनिबद्धं वर्तते अथर्ववेदादिषु आयुर्वेदादिषु तादृशानि तत्त्वानि उद्धृत्य यदि आधुनिकविज्ञानेन सह आधुनिकचिकित्सापद्धत्या सह यदि सम्मेलनं कुर्मः कारयामश्चेत् यतोहि अयं सुवर्णः कश्चन कालः अतः तदानीम् अस्माकं या वैज्ञानिकी भाषा इति उच्यते अस्माभिः तदानीमेव सिद्ध्यति तदानीमेव विकसितभारते संस्कृतस्य भूमिकां वयं प्रतिपादयितुं शक्नुमः इदानीम् IKS इत्यादिषु इण्डियन् नालेज् सिस्टम् भारतीयज्ञानपरम्परा इत्यत्र एतादृश एव प्रकल्पाः तत्र सन्ति अतः अयम् अस्माकं कृते सुवर्णः कालः इदानीं यदि वयं तद्दिशि प्रयत्नं न कुर्मः तदानीं मन्ये यः भागः इदानीं अन्तर्निहितो वर्तते स भागः कदाचित् बहिर्नायात् अतः तद्दिशि अस्माकं यत्नः स्यात् वैज्ञानिकं तत्त्वं आधुनिकं तत्त्वं भाषायाः अस्याः यदस्ति तद् अस्माभिः उद्धर्तव्यमस्ति अस्तु बहु सम्यक् वयस्य अत्र भवदीयवचनोपन्यासेन मन्ये अस्मदीयाः येऽपि दर्शकाः ते सर्वे प्रेरिताः भवेयुः यत् कथमिव संस्कृतस्य गौरवं भवादृशः युवा तत्र वर्धयन् अस्ति इति तावत् पुनरपि अहम् अत्र भवते धन्यवादं समर्पयामि नमश्च करोमि अहमपि आनन्दम् अनुभवामि यद् भवादृशाः युवानः अत्र एतादृशकर्मणि निरताः सन्ति संस्कृतप्रचारे प्रसारे च बद्धदीक्षाः सन्ति तदर्थं भवतः गणाय च हार्दम् अभिनन्दनं हार्दाः साधुवादाश्च वितन्यन्ते धन्यवादः शोभनः प्रेरकः हि संवादः एषः। सुहृदः दर्शकाः
संवादसरणिक्रमः सन्दर्शितः एव अधुना अस्माभिः। साम्प्रतमस्ति समयः सङ्गीतसरण्याः संसारणस्य। निखिलवैभवपूरितं मम भारतं भुवि राजते। आत्मनिर्भर भारते मम जीवनं सुविराजते। शास्त्रसारसमन्वयार्पितचित्तविद्याधारिणां देशरक्षणतत्पराणां देश एव च भारतम्। निखिलवैभवपूरितम् आत्मतत्त्वनिवेदनैर्जगद्भासयच्च भारतं। पूर्वसूरिभिरार्षभारतशिल्पिभिः प्रतिदर्शिते। न्यायमार्गे राजशासनकारिणां भूभारतम्। निखिलवैभवपूरितम्। सम्यक् दर्शकाः, भवद्भिः दर्शकैः एव भवामः प्रेरिताः वयं। तत्रापि जीमेल्, फेस्बुक्, एक्स्, यूट्यूब् इत्येतदन्तर्जालपटलान्तर्गतं भावत्कं प्रतिक्रियाप्रक्रमं वीक्ष्य नूनं वयम् अनुप्राणिताः भवामः। अस्तु, साम्प्रतं तु सूचयति समयः अस्मान् यत् विनिर्धारितः अर्धहोरावधिः समापितप्रायः एव इति। दर्शकाः, तर्हि अग्रिमे अङ्के सर्वं संस्कृतमयं समीकर्तुं सहर्षमागमिष्यामः वयम् इति सूचयन्तः सादरं सम्प्रति वार्तावल्याः एतम् अङ्कं समापयितुं विरमामः वयं। स्वस्ति समस्मै समस्यै नमश्च भवते भवत्यै। सस्यश्यामलपूरितं खलु भावयेन्मम भारतं। घोरशस्त्रसुरक्षितं ननु भावयेन्मम भारतं। स्नेहसुन्दरराजितं च हि भावयेन्मम भारतम्। आत्मनिर्भरशोभितं खलु भावयेन्मम भारतम्। निखिलवैभवपूरितं मम भारतं भुवि राजते। आत्मनिर्भर भारते मम जीवनं सुविराजते। शास्त्रसारसमन्वयार्पितचित्तविद्याधारिणां देशरक्षणतत्पराणां देश एव च भारतम्। निखिलवैभवपूरितम् आत्मनिर्भर भारतम्। भारतं भारतं भारतम्।